ॐ सृष्टौ या सर्गरूपा जगदवनविधौ पालनीया च रौद्री संहारे चापि यस्याः जगदिदमखिलं क्रीडनं या पराख्या पश्यन्ति मध्यमाथो तदनु भगवती वैखरी वर्णरूपा सास्मद्वाचं प्रसन्ना विधिहरिगिरिशाराधितालङ्करोतु सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अनन्तसंसारसमुद्रतारनौकायिताभ्यां गुरुभक्तिदाभ्यां वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् ॐ शान्तिः शान्तिः शान्तिः। मातृपितृ चरणकमले गुरूणां च चरणकमले स्मृत्वा अस्य प्रभासतीर्थस्य मद्हृदयस्य च अधिष्ठाता श्री सोमनाथ महादेवः व्यपाश्रियते मया। भगवतः शब्दब्रह्मणः अनुकम्पया वर्षऋतौ श्रावणे मासे शुक्लपक्षे प्रथमायां शुभतिथौ भृगुवासरे अस्मिन् परमपावने अवसरे शिवतत्त्वस्योपरि स्वबालवाण्या वक्तुम् अवसरः प्राप्तः इत्येव अस्ति श्रीगुरुणा रोपितस्य बीजस्य विकासः। कथितमपि अस्ति उत्तररामचरिते सर्वथा ऋषयो देवाश्च श्रेयो विधास्यन्ति। अद्य गुर्जरराज्यस्थेन एकमात्रेण श्री सोमनाथ संस्कृतविश्वविद्यालयेन श्रावणमासस्य परमपावने अवसरे प्रथमदिवसे प्रारब्धोऽयं प्रकल्पः, यत्र आभासीयमाध्यमेन स्थित्वा विभिन्नैः शिवतत्त्वस्योपरि कृताध्ययनैः अत्र आगत्य शिवतत्त्वस्योपरि प्रतिदिनं स्वबुद्धि अनुसारं स्वाध्ययनानुसारं सत्सङ्गः करिष्यन्ते। तत्र अहं कारितः प्रथमः इति भगवतः श्री सोमनाथस्य तथा च श्रीगुरोः अस्ति अहेतुकी कृपा। अधुना अधिकसमयं न नीत्वा उपस्थितान् सर्वान् शिवतत्त्वश्रवणप्रियान् संस्कृतानुरागिणश्च प्रणम्य साक्षात् सत्सङ्गे प्रविशामः। अस्माभिः सर्वैः पुराकालस्य बहव्यः कथाः प्रतिदिनं श्रूयन्ते एव। तत्र कियदंशः शास्त्रोक्तः उत कियदंशः केनचन लेखकेन कल्पितः इति सत्यासत्यतयोः मध्ये अस्माकं बहव्यः शङ्काः भवन्ति। परन्तु अद्य अस्माकम् अस्य विषयस्य सत्सङ्गानन्तरम् अस्माकं मनसि कियती शङ्का इति न विचारणीयं भविष्यति, परन्तु अस्माकं मनसि कियती उत्पन्ना श्रद्धा इति आकलनीयम् अस्माभिः भविष्यति। कारणं शङ्कायाः तु भक्षणं व्याख्यानानन्तरं स्वतः एव भविष्यति। कारणं कथितमस्ति, कः करिष्यति शङ्कायाः भक्षणं? शङ्कया भक्षितं सर्वं त्रैलोक्यं सचराचरं सा शङ्का भक्षिता येन तस्मै श्रीगुरवे नमः। गुरुः एकः एव तादृशः अस्ति यः अस्माकं शङ्कायाः भक्षणं कर्तुं समर्थः अस्ति। तर्हि श्री सोमनाथ महादेवः साम्बसदाशिवः तु परात्परगुरुरूपः अस्ति। श्रीशिवेन अस्माकं हृदये स्थिते श्रीशिवेन सति अस्माकं हृदये शङ्काः कया रीत्या स्थास्यति? अर्थात् श्री साम्बसदाशिवः स्वतः अस्माकं शङ्कायाः नाशः करिष्यति। अस्माकं श्रद्धायाः रक्षणं संवर्धनमपि श्री सोमनाथ करकमलयोर्मध्ये एव अस्ति। कारणं का अस्ति श्रद्धा इति प्रश्ने सति श्रीरामचरितमानसः उत्तरं ददाति यत् भवानी शङ्करौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति
सिद्धः स्वान्तस्थमीश्वरं साक्षात् पराम्बिका भगवती भवानी एव श्रद्धा अस्ति। यदि अस्माकं हृदये श्री शिवतत्त्वस्य प्रकाशः भविष्यति चेत् श्रद्धायाः प्रकाशनं भवेद् वा न भवेत् इति शङ्कायाः नास्ति तत्र स्थानः। कारणं शिवस्य प्रकाशनेन एव शक्तेः अपि श्रद्धायाः अपि प्रकाशनम् अस्माकं हृदये भविष्यति एव। तौ एव भवानी शङ्करो आत्मनि श्रद्धास्थापनाय समर्थौ स्तः इति वयं जानीमः। अस्माकम् आधाररूपः तु महादेवः अस्ति इति तु निश्चयः एव अस्ति, परन्तु केवलम् आधारस्य आधारेण हस्ते हस्तं दत्वा न स्थातव्यम् अस्ति अस्माभिः। कारणं शास्त्रे इत्यस्य विषयस्य उपरि अपि वचनानि प्राप्यन्ते। तत्र एकः श्लोकः स्मर्यते मया अधुना, यत् उद्यमः साहसं धैर्यं बुद्धिः शक्तिः पराक्रमः षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्। अर्थात् यस्मिन् नरे एते वर्णिताः गुणाः सन्ति तमेव नरं देवः साहाय्यं करिष्यति। यः आदिनम् एवमेव स्वपिति तं नरं देवाः साहाय्यं कर्तुं नागमिष्यन्ति इत्यर्थं। तर्हि प्रश्नः भवति यत् अस्मासु श्रद्धास्थापनाय के गुणाः आवश्यकाः सन्ति श्रद्धास्थापनाय। तर्हि भगवत्पादैः तत्र विवेकचूडामण्यां 25तमे श्लोके उत्तरं दत्तमस्ति यत् शास्त्रस्य गुरुवाक्यस्य सत्यबुद्ध्यावधारणं सा श्रद्धा कथिता सद्भिः यया वस्तुपलभ्यते। शास्त्राणां गुरूणां यानि कानि च वाक्यानि सन्ति तेषां समेषां सत्यबुद्ध्या अर्थात् निश्चलबुद्ध्या कपटरहिता या बुद्धिः अस्ति तया अस्माभिः यदि अवधारणं ग्रहणं भविष्यति चेदेव अस्माकं जीवने अस्माकम् आत्मनि अस्माकं मनसि श्रद्धायाः स्थापनं भविष्यति। तथा अनेन श्लोकेन मम मनसि एकं वाक्यमपि आगच्छति, तद् वक्तव्यमस्ति अस्मिन् अवसरे इति अर्थम् अहं वच्मि यत् किञ्चन पद्ममस्ति, कमलमस्ति, तर्हि कमलस्य जीवनचक्रं कीदृशः भवति। यदा सूर्योदयः भवति तदा कमलम् उद्घाटितं भवेत्, यदा सूर्यास्तः भविष्यति तदा कमलं पीहितं भविष्यति। तावत्पर्यन्तं आजीवनपर्यन्तं तस्य तादृशः एव अस्ति, परन्तु यावत्पर्यन्तं सः सरोवरस्थः अस्ति तावत्पर्यन्तमेव तस्य जीवनस्य चक्रः चलति। यदा सरोवरात् तस्य दूरिः भवति, तस्य नालः विच्छिन्नः भवति सरोवरात्, ततः सः नित्यकालपर्यन्तं सः पिहितं भविष्यति। तथैव रीत्या शिष्यः अस्ति पद्मं। शिष्यस्य यदि सरोवररूपी ग्रन्थात् गुरोः अथवा च इष्टात् दूरिः भविष्यति चेत् तस्य जीवनं निरर्थकम् अस्ति। शिष्यस्य कृते इति ध्यातव्यं सदैव भविष्यति यत् कैश्चित् कारणैः तस्य गुरोः शास्त्रात् इष्टात् वा दूरी भविष्यति चेत् सः स्वात्मानं स्वकर्तव्याञ्च सदैवस्य कृते विस्मरिष्यन्ति। अधुना मुख्यविषयं प्रति सरामः यद् अस्माभिः श्रद्धाविश्वासरूपिणो भवानीशङ्करौ कथं ज्ञायेते चेत् उत्तरमस्ति यत् यैः शिवतत्त्वं ज्ञातं तैः कया रीत्या शिवतत्त्वं ज्ञातम् इति यदि अस्माभिः श्रवणं भविष्यति, श्रावणमासः प्रचलति इत्यर्थं श्रवणस्य अस्ति माहात्म्यं, यदि अस्माकं श्रवणं भवेत् तादृशं यत् शिवतत्त्वस्य ज्ञानं कया रीत्या भविष्यति, तादृशं श्रवणं भविष्यति, तस्योपरि वयं चिन्तनं करिष्यामः, तच्चिन्तनेन अस्माकं हृदये अनुभूतेः रसः उत्पन्नः भविष्यति। तस्य रसस्य आधारेण मार्गः ज्ञायते यत् कः मार्गः शिवतत्त्वस्य इति। तादृशमेव एवम् एकं व्याख्यानम् अस्माभिः अद्य सत्सङ्गे गृह्यते। श्री मार्कण्डेय ऋषेः कथा तु अस्माभिः सर्वैः श्रुता एव अस्ति यत् मृकुण्डु ऋषेः तथा च मातुः मनस्विन्याः एकः पुत्रः जातः बहुकालानन्तरः। तस्य नाम कृतः मार्कण्डेयः। मार्कण्डेयस्य आयुष्यं 16 वर्षपर्यन्तमेव लिखितमस्ति विधात्रा। तर्हि मार्कण्डेयेन बाल्य अवस्थायामेव शिवस्य स्तुतिं कृता, तत्पश्चात् मृत्योः उपरि तेन विजयः प्राप्तः इति सामान्यकथा अस्माभिः सर्वैः ज्ञायते एव। परन्तु
तत्र शास्त्राधारेण श्लोकैः कया रीत्या एकमेकं श्लोकं गृहीत्वा शब्दब्रह्मणि अस्माकं मनः बद्ध्वा कया रीत्या कथायाः रसपानम् अनुभूतेः पानं भविष्यति इति कदाचित् अस्माभिः अधुना पर्यन्तं न ज्ञायते इति। तर्हि अस्माकम् आधारग्रन्थः कः भविष्यति मार्कण्डेय ऋषेः कथायाः कृते? अस्ति तत्र मार्कण्डेय ऋषेः कथा, तत्र मार्कण्डेयपुराणे अपि अस्ति। परन्तु अद्य अस्माभिः नूतनः एव शिवरहस्यं नाम्नः ग्रन्थस्य कथा तत्र प्राप्यते मार्कण्डेय ऋषेः। सा कथा अस्माभिः गृह्यते। शिवरहस्यं नाम्नः यः ग्रन्थः अस्ति तत्र चतुर्थे अंशे 14 श्रीपरमात्मना शिवेन मार्कण्डेयस्य कृतस्य रक्षणस्य कथा आगच्छति। अस्माकं वैयाकरणानां तु शिवेन सह तथा च 14 संख्यया सह अपि प्राचीनसम्बन्धः अस्ति। इत्यर्थं भाग्येन अत्रापि शिवः प्राप्तः, 14 संख्या अपि प्राप्ता। 14 अध्याये तत्र एव अन्तर्हिते मार्कण्डेयेन कृता शिवस्तुतिः प्राप्यते। तस्याः शिवस्तुतेः नाम अस्ति श्रीचन्द्रशेखराष्टकम्। अतीव मनोहर स्तोत्रम् अस्ति श्रीचन्द्रशेखराष्टकम् 14 अध्याये। 14 अध्याये वयं अस्य एव स्तोत्रस्य आधारेण सम्पूर्णां कथां श्रोष्यामः इति। पूर्वस्मिन् 13 अध्याये किम् अभवत् इति अस्माभिः ज्ञातव्यमस्ति, अन्यथा वयं न ज्ञातुं शक्नुमः यत् 14 अध्याये किम् अभवत्। इत्यर्थं 13 अध्याये मार्कण्डेयेन पित्रोः मनसि निहितं दुःखं दृष्टं। नारदमुनिना स्वमृत्योः विधानमपि श्रुतम्। ऊनषोडश वर्षे मृत्योः वार्ता श्रुत्वा अपि तस्य मुखे भयस्य एकापि रेखा नागता। सः मार्कण्डेयः सहसा उत्थाय स्वगृहे यत् शिवलिङ्गम् आसीत् तत्र गतः। तत्र गत्वा 14 अध्याये प्रथमः एव श्लोकः मार्कण्डेयः वदति। तर्हि वयं सर्वे सावधानतया 14 अध्यायं प्रति प्रविशामः। श्रीमार्कण्डेय उवाच। संस्थिते शङ्करे साम्बे का चिन्ता चान्तकान्मम, यस्य संस्मरणादेव जन्ममृत्युभयं नहि। प्रथमोऽयं श्लोकः 14 अध्याये। अत्र सः पितरौ कथयति यत् हे तात, हे मातः, मत्पक्षे भगवती पराम्बा तथा च महादेवः अस्ति। इत्यर्थं भवद्भ्यां चिन्ता न करणीया। चिन्ता का करणीया? कारणं किं कारणं चिन्ता न करणीया? कारणं कथयति यस्य संस्मरणात् जन्मनः मृत्योः च भयं गच्छति, उभयोः भयं गच्छति। मुख्यं भयं मनुष्यस्य जीवने एतयोः द्वयोः एव भविष्यति चेत् अन्य का चिन्ता करणीया? इत्यर्थं कथयति का चिन्ता चान्तकान् मम, यमः यदि साक्षात् आगमिष्यति तर्हि अपि मम कृते कापि चिन्ता नास्ति। किमर्थं? कारणं मम आश्रयः दृढाश्रयः अस्ति। मम आश्रयः एवमेवं न चितः अस्ति यत् केनचन जनेन उक्तं यत् शिवस्य उपासना करणीया एवं च मया प्रारब्धा, तादृशं नास्ति। मम दृढाश्रयः अस्ति। बाल्यकालादारभ्य अद्य यावत् पर्यन्तं मया एकमेव आश्रयः गृहीतः, साम्ब सदाशिवः। अत्र सः पितरौ प्रति कथयति यत् हे तात, हे मातः, मत्पक्षे भगवती पराम्बा तथा च साम्ब सदाशिवः अस्ति। पराम्बया सह शिवः मत्पक्षे अस्ति। तर्हि चिन्ता का करणीया? तत्र शिवः इति शब्दः न प्रयुक्तः श्लोके इति अस्माभिः ज्ञातव्यं भवति। कथितमस्ति संस्थिते शङ्करे साम्बे। शङ्करः इति पदं किमर्थं प्रयुक्तः अस्ति तत्र इति अपि विचारणीयमस्ति। शङ्करः, शं कल्याणं करोति यः सः शङ्करः। तत्र कथितमस्ति यस्य नाम एव अस्ति शङ्करः, तस्य मत्पक्षे स्थितौ कया रीत्या मम कृते यमस्य रथः आगमिष्यति? चिन्ता न करणीया, व्यर्था अस्ति भवतोः चिन्ता इति मार्कण्डेयेन उक्तं। तादृशस्य शङ्करस्य उपस्थितौ यमः अन्तकात् का चिन्ता, अर्थात् मम मनसि यमस्य भयं नास्ति, चिन्ता नास्ति इति 16 वर्षीयः न परन्तु 14 वर्षीयः मार्कण्डेयः वदति। तत्र द्वितीय तृतीय च श्लोकेऽपि महादेवस्य अप्रतिम माहात्म्यं वर्णितमस्ति।
तल्लिङ्गार्चा प्रभावेन मृत्युश्चाहं मृतिप्रदः यस्यार्चनेन भगवान् विष्णुत्वं प्राप वै हरिः पद्मासनोऽपि यस्यार्चा प्रभावात् सर्गमाप्तवान् रुद्रोऽपि चान्ते संहारं कुर्वस्त्रिजगतीतले इन्द्रोऽपि इन्द्रत्वमापन्नस्तथान्ये देवदानवः। अत्र किमुक्तमस्ति? एतेषु श्लोकेषु कथयति यत् यस्य अर्चनेन श्रीहरिणा विष्णुपदं प्राप्तं, यस्य अर्चनेन पूजनेन स्तुत्या श्रीहरिः विष्णुपदं प्राप्तवान्, यस्य अर्चनेन पद्मासनस्थः श्रीब्रह्मा ब्रह्माण्डस्य सर्जनं कया रीत्या करणीयम् इति विधि ज्ञातवान्, यस्य अर्चनेन रुद्रः संहारकार्यम् आप्तवान्, तथा च यस्य अर्चनेन इन्द्रेण स्वर्गस्य नृपस्य पदं प्राप्तं, तादृशः मम इष्टः अस्ति। एवमेव मम इष्टः नास्ति, मम इष्टः तादृशः अस्ति। तर्हि तादृशे इष्टे मयि श्रद्धा अस्ति इत्यर्थं मम मनसि शङ्कायाः किञ्चिदपि स्थानं नास्ति इत्यर्थं। ततः अनन्तरं कथयति तत्र यत् तल्लिङ्गार्चा प्रभावेन मृत्युश्चाहं मृतिप्रदः। मम इष्टः एतादृशः अस्ति येन विष्णोः पदं दत्तं, येन ब्रह्मणा कया रीत्या सर्जनं कर्तव्यम् इति विधि दत्तः, येन रुद्रस्य संहारकार्यम् अपि दत्तं, तथा च येन इन्द्रः इन्द्रत्वमापन्नः, तादृशः शङ्करः शिवः अस्ति। तस्य लिङ्गस्वरूपस्य अर्चकः अस्मि अहं। तल्लिङ्गार्चा प्रभावेन तस्य लिङ्गस्वरूपस्य अर्चनस्य प्रभावेन अहं किं करिष्यामि? मृत्युश्चाहं मृतिप्रदः, मृत्योः अपि मृत्युपदं दास्यामि। अर्थात् यमः यदि मम समक्षे आगमिष्यति चेत् मृत्युः मां किं मारयिष्यति? अहं मृत्युं मारयिष्यामि। कारणं मम इष्टः दुर्बलः निर्बलः नास्ति, सम्पूर्णस्य ब्रह्माण्डस्य परात्पर आदिगुरुरूपः शङ्करः मम इष्टः अस्ति इत्यर्थम्। ततः अनन्तरं वैदिकमहामृत्युञ्जयमन्त्रस्वरूपवद् एव एकः श्लोकः अपि अस्माभिः तत्र दृश्यते। त्र्यम्बकं विरूपाक्षं सुगन्धिं पुष्टिवर्धनम् अमृतत्वं प्रयाम्येव मृत्योर्मुच्येयमेव हि। अर्थात् त्रिनेत्रधारिणं विशिष्टरूपचक्षुधृतं सुवासपूर्णं वा पवित्रगुणयुक्तं शिवकारिणं कल्याणकारिणं स्तुत्वा मृत्योः मुच्येयं, मृत्युतः अहं मोक्षं प्राप्स्यामि इति। तथा अमृतत्वम् अपि प्राप्स्यामि, अमृतत्वमपि प्राप्स्यामि। तत्र भविष्यकालस्य प्रयोगः नास्ति श्लोके, तत्र अस्ति अमृतत्वं प्रयामि, अमृतत्वं प्रति गच्छामि, वर्तमानकालस्य प्रयोगः अस्ति तत्र। तर्हि शब्दानां या चमत्कृतिः अस्ति शास्त्रेषु, सा चमत्कृतिः गुरुकृपया एव ज्ञायते। अत्र उपयुक्तः लट् लकारः कीदृशमस्ति? वर्तमान सामीप्ये वर्तमान वद्वा इति एकं सूत्रमस्ति। तत्र किम् अस्ति? यत् अमृतत्वम् अहं प्राप्स्ये, भविष्ये मम पार्श्वे अमृतकलशः आगमिष्यति इति न, परन्तु मम पार्श्वे अमृतम् अस्ति एव। कया रीत्या? कारणं मम दृढाश्रयः शिवे अस्ति। यस्य दृढाश्रयः शिवे अस्ति तस्य पार्श्वे अमृतम् अस्ति एव। तर्हि भविष्ये अमृतस्य आगमनं भविष्यति इति न, अमृतत्वं प्रयामि, अमृतत्वम् अस्ति एव मम समक्षे, केवलं मया ग्रहीतव्यम् अस्ति इति कथयति। ततः श्लोकपङ्क्तिः आगच्छति इत्युक्त्वा स प्रणम्याम्बां पितरं बाष्पविक्लवम्। एतादृशानि वाक्यानि उक्त्वा सः अम्बां पितरं च प्रणामानि कृत्वा, किं तत् प्रणामानि कृत्वा किं? तथि मा शुचस्त्वम् इति प्रोच्य जगाम तपसे वनं। भवद्भ्यां चिन्ता न करणीया, मा शुचस्त्वं, भवद्भ्यां चिन्ता न करणीया इति उक्त्वा अहं किमर्थं चिन्ता न करणीया? कारणम् अहं भवतः पुत्रः कुत्रापि न गमिष्यति इति अस्ति भवतः पुत्रस्य विश्वासः इति। तत्र किमस्ति? उक्तमस्ति च मार्कण्डेयेन तत्र यत् तत्र दृष्टं यत् इत्युक्त्वा स प्रणम्याम्बां पितरं बाष्पविक्लवम्। मातृपितृनेत्राणि कीदृशानि आसीत्? बाष्पविक्लवानि, बाष्पविक्लवम् इति।
अर्थात् जलधारया विक्लवम् आसीत्। ततः किं कथयति यत् किं कारणं भवतोः चिन्तायाः, न कार्या चिन्ता, चिन्ता न कार्या। किमर्थं? निश्चित्य निश्चयं कृत्वा ईश्वरे शिवे विश्वसितं। पिता हे तात हे मातः भवन्तौ ईश्वरे विश्वसितं। लोट् लकार मध्यम पुरुष द्विवचन। भवन्तौ ईश्वरे विश्वसितं कारणं तत्र एकः श्लोकः अपि अस्ति, प्रतिश्वासे सविश्वासं शिवं स्मर दिने दिने पुनः श्वासे न विश्वासः आगमिष्यति वा न वा। अद्य श्वासः अस्ति, श्वः उत्थानं भविष्यति चेत् तस्य आगमनं न अपि भविष्यति चेत् किं कर्तव्यम् इत्यर्थं प्रतिश्वासे शिवस्य स्मरणं भविष्यति। श्वासः यदा अन्तर्गच्छति तदापि शिवः, बहिरागच्छति तदापि शिवः। एतादृशया रीत्याः शिवस्य मार्गः प्राप्स्यामः इति। तत्र वने गत्वा तेन किं कृतम् इति अपि उक्तमस्ति। रुद्रसूक्तैः तथा च पञ्चब्रह्मभिः तेन उपासना कृता, तपस्या कृता। पञ्चब्रह्मभिः अर्थात् किम्? अस्माभिः विचार्यते यत् कदाचित् पञ्चब्रह्मभिः इत्यस्य अर्थद्वयं भविष्यति परम्परया। पञ्चब्रह्मभिः अर्थात् पञ्चाक्षरमन्त्रैः, पञ्चाक्षरमन्त्रे यानि कानि च अक्षराणि सन्ति तानि सर्वाणि ब्रह्मस्वरूपाणि इत्यर्थं पञ्चब्रह्मभिः भवेत्। तथा च पञ्चायतनपूजया अपि कदाचित् तेन तपस्या कृता वर्तते, तर्हि अपि पञ्चब्रह्मभिः इति भवति। परन्तु रुद्रसूक्तमपि निश्चितं। रुद्रसूक्तैः तु तेन तपस्या कृता इति। रुद्रसूक्तस्य बहूनि पारायणानि तेन कृतानि इति तपस्यायाः मुख्यस्वरूपं तस्य। तथा च शिवं प्रसत्तुं प्रायतत अर्थात् प्रयत्नं कृतवान्। यदा तस्य जीवनस्य अन्तिमः दिवसः आसीत् तदा किम् अभूत्? तर्हि तत्र उक्तमस्ति, तस्यैवं वर्तमानस्य तदन्तिमदिने द्विजे समानेतुमथाभ्यागात् क्रूरः पाशकरोऽन्तकः। तस्य जीवनकालस्य अन्तिमे दिवसे मृत्युरूपी पाशं हस्ते धृत्वा अन्तकः अर्थात् यमः उपस्थितः जातः। तत्र यमस्य अतीव बीभत्सरूपः तत्र शिवरहस्यस्य 14 अध्याये वर्णितम् अस्ति। तदः वयं न ग्रहीष्यामः, परन्तु तद्रूपं दृष्ट्वा मार्कण्डेयः कीदृशः स्थितः आसीत् तद् अत्र लिखितमस्ति यत् भयस्य चापि भयदैः सदूतैः संवृतो ययौ, भयदैः दूतैः संवृतः आवृतः सः भयस्य कारणेन शिवलिङ्गं प्रति ययौ। भयस्य कारणेन शिवलिङ्गं प्रति ययौ। यमः आगतः इति दृष्ट्वा सः त्वरिततया धावनं कृत्वा शिवलिङ्गं प्रति ययौ। तत्र किमभूत्? ततः लिखितमस्ति यत् मार्कण्डेयमिलिताक्षं शिवपूजैकतत्परं बालं धृतव्रतं धीरमाजुहाव यमः तदा। तमिलिताक्षम् अर्थात् पिहितनेत्रं, पिहितानि नेत्राणि अस्ति यस्य सः मिलिताक्षं पिहितनेत्रं। शिवपूजायां तत्परः मार्कण्डेयः आसीत्। तं दृष्ट्वा यमः अवदत्। किम् अवदत्? हे बालः, त्वं किं शिवपूजां कृत्वा मां भीषयसे, मां भयं प्रदातुं प्रयतते? अहं शिवपूजां दृष्ट्वा भयं न ग्रहीष्यामि, अहं न बिभेमि शिवपूजां दृष्ट्वा। यत् शिवः आगमिष्यति एवं च भवतां किं करिष्यति? रक्षणं करिष्यति। सः वदति, मत्पाशैः बद्धानां नास्ति कुत्रापि शरणं, यं प्रति मम यमपाशः गच्छति तस्य कुत्रापि शरणं नास्ति तस्य कोऽपि रक्षकः। आगच्छतु, अद्य वयं पश्यामः कः भविष्यति ते रक्षकः इति। तत्र चैलेंज इति दत्तमस्ति तत्र, यत् कः भविष्यति तव रक्षकः इति उक्तमस्ति। तर्हि ततः भीतिं प्राप्त्वा मार्कण्डेयः लिङ्गस्य आलिङ्गनं अकरोत्। मार्कण्डेयेन लिङ्गं प्रति गत्वा दृढतया लिङ्गस्य आलिङ्गनं मार्कण्डेयः अकरोत्। तत्र श्लोकः अस्ति, तमासन्नगतं वीक्ष्य अन्तकं गणसंवृतं विवृत्तनयनं क्रूरं लिङ्गमालिङ्ग्य तस्थिवान्। किमस्ति तत्र? तदा आसने स्थित्वा मार्कण्डेयेन दृष्टं यत् यमः तु अस्ति, परन्तु यमस्य गणाः अपि आगच्छन्ति मां नेतुं।
कारणं यमेन ज्ञातं यत् अत्र तु सरलतया अयं न आगमिष्यति इत्यर्थं यमस्य गणः अपि आगच्छति। तत्सर्वं दृष्ट्वा लिङ्गमालिङ्ग्यतस्थिवान् सः लिङ्गमालिङ्ग्यतस्थिवान् स्थितः लिङ्गमालिङ्ग्ये। ततः लिङ्गमालिङ्ग्य तेन किं कृतं? लिङ्गमालिङ्ग्य मार्कण्डेयेन शिवस्य स्तुति प्रारब्धा। शिवस्य स्तुति प्रारब्धा। यथा परम्परायां कथ्यते सावधानतया शृणु। अधुना स्थिरं सावधानं च भूत्वा सर्वे श्रोतारः शृण्वन्तु। किं यत् अत्र स्तोत्रे स्तुत्याम् आश्रये इति धातोः योगे सदैव द्वितीया विभक्ति आगमिष्यति। तथा च द्वितीया विभक्त्यन्तः ये केऽपि शब्दाः सन्ति ते सर्वेपि भगवान् शिवस्य चन्द्रशेखरस्य साम्बसदाशिवस्य च विशेषणानि सन्ति। विशेषणानि अर्थात् गुणाः सन्ति शिवस्य। अत्र अतीव अद्भुतं स्तोत्रमस्ति। यदि अस्माभिः पठ्यते चेत् अस्माकम् अर्थबोधनं सरलतया न भवति। वैयाकरणानां कृते अपि कष्टकरम् अस्ति स्तोत्रमिदं, कारणं समासभाषया अत्र बहु शब्दानां कथा कृता अस्ति। एकस्मिन् शब्दे एव सम्पूर्णा कथा ग्रथिता अस्ति श्रीमार्कण्डेयेन। कदाचित् व्याकरणस्य अपि ज्ञाता भवेत् इति भवेदेव, कारणं ऋषिपुत्रः आसीत् इत्यर्थम्। अथ अधिकं समयं न गृहीत्वा श्रीमार्कण्डेयकृतं चन्द्रशेखराष्टकं श्रीमार्कण्डेय उवाच। रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकं क्षिप्रदग्धपुरत्रयं त्रिदशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मम किं करिष्यति वै यमः। यमः मम किं करिष्यति। यदि भाषायां वयं ग्रहीष्यामः तर्हि गुर्जरभाषायां किं भविष्यति? यम मारुः कर लेवानो छे, तादृशं वयं वदामः यमः मम किं करिष्यति इति। तर्हि किम् अस्ति अत्र प्रथमश्लोके? श्लोके सर्वत्र चन्द्रशेखरस्य विशेषणानि सन्ति इति तु मया उक्तं। तर्हि प्रथमः शब्दः अस्ति रत्नसानुशरासनं। भवद्भिः अपि श्रोतृभिः चन्द्रशेखराष्टकं हस्तयोर्मध्ये गृहीत्वा ततः अनन्तरम् अयं व्याख्यानः श्रोतव्यः इति। रत्नसानुशरासनम् इति प्रथमपदमस्ति। द्वितीयविभक्त्यन्तं पदमस्ति रत्नसानुशरासनं। रत्न अर्थात् रत्नानि, रत्न अर्थात् रत्नानि। सानु अर्थात् किं? सानु अर्थात् किं भवति? तर्हि सानु अर्थात् पर्वतस्य यः शिखरः भवति तत्र समतलः भागः भवति, समानः भागः भवति। यत्र गृहनिर्माणं भवेत्, राजगृहनिर्माणमपि भवितुं शक्यते पर्वते, तादृशः समानः यः भागः अस्ति सः सानु। रत्नसानुः अर्थात् समानभागयुक्तः यः पर्वतः आसीत् तादृशः पर्वतः। तथा च यस्य पर्वतस्य अन्तर्स्थाने बहूनि रत्नानि आसीत् तादृशः पर्वतः कः? सुमेरुपर्वतः। रत्नसानुः अर्थात् सुमेरुपर्वतः। सुमेरुपर्वतस्य किम् अस्ति वार्ता अद्य? तर्हि कथयति रत्नसानुशरासनं। शरासनं, शरासनम् अर्थात् किं? शरासनम् अर्थात् शराः, शराः अर्थात् बाणाः, बाणाः शराः अस्यन्ते अर्थात् क्षिप्यन्ते। शराः क्षिप्यन्ते येन तत् शरासनं। शरासनम् अर्थात् किं? धनुषः। वयं भाषायां किं वदामः? धनुष्यं। तस्य संस्कृतभाषायां शब्दः अस्ति धनुः, धनुः अस्ति तत्र। तर्हि सुमेरुपर्वत, साक्षात् सुमेरुपर्वतमेव धनुरूपेण येन युक्तं, सुमेरुपर्वतं यस्य धनुष्य अस्ति तादृशः शिवः इति उक्तमस्ति। तर्हि रत्नसानुशरासनम् अर्थात् रत्नसानु सुमेरुपर्वतं शरासनं कृतं येन तादृशः शिवः। सम्पूर्णा कथा आगमिष्यति श्लोके। तर्हि भवते शनैः शनैः ज्ञानं भविष्यति। किम् अस्ति अत्र? शरासनम् अर्थात् शराः बाणाः अस्यन्ते इति तु उक्तं मया। ततः अनन्तरं शब्दः अस्ति यत्
तस्य समासविच्छेदः भविष्यति। रत्नसानुशरासनम् अर्थात् येन सुमेरुपर्वतमेव धनुरूपेण गृहीतः तादृशः शिवः तं शिवम् अहम् आश्रये, तं चन्द्रशेखरम् अहम् आश्रये। रत्नसानुः एव शरासनं कृतं येन सः रत्नसानुशरासनः इति समासविच्छेदः। एका श्रुतिः अस्ति। किमर्थं रत्नसानुशरासनम् इति कथं भवेत्? पर्वतस्य धनुरूपेण ग्रहणं कया रीत्या भविष्यति? गिर्नारं गृहीत्वा धनुष्यं वयं निर्मातुं शक्नुमः? न शक्नुमः। तर्हि किम् अस्ति अत्र तत्त्वम् अस्य? तर्हि श्रुतिः अस्ति यत् सुमेरुः पर्वतः पृथ्वी मध्ये आसीत्। श्लोकः अस्ति, यत् सुमेरुः पृथिवी मध्ये श्रूयते न च दृश्यते, श्रूयते न च दृश्यते, श्रूयते परन्तु दृश्यते न। सुमेरुः कुत्र अस्ति? सुमेरुः पृथ्व्याः मध्ये आसीत्, अस्ति वा इति उक्तमस्ति श्लोके। इत्यर्थं कदाचित् येन केन्द्ररूपेण सुमेरुः पर्वतः स्थापितः तत् केन्द्ररूपेण धनुः अस्ति। तस्य केन्द्ररूपः कीदृशः अस्ति? तादृशम् एतादृशं वर्तुलाकारं कृत्वा एतादृशं भविष्यति। तादृशः एव आकारः सुमेरुः पर्वतस्य अपि भवेत् इत्यर्थं तं सुमेरुपर्वतं किम् उक्तं? धनुः इति उक्तम् इति अत्र लिखितमस्ति। ततः रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं, रजताद्रिशृङ्गनिकेतनं। तत्र किमस्ति? रजत अर्थात् अस्माभिः किं गृह्यते भाषायां? रजतः अर्थात् धातुः, चान्दी धातुः अस्माभिः कथ्यते भाषायां। परन्तु अत्र रजतः इत्यस्य अर्थः अस्ति शुक्लवर्णीयः, शुभ्रवर्णीयः इति अत्र अर्थः अस्ति। तर्हि किं शुभ्रवर्णीयः? रजत अद्रि, अद्रि पौराणिकाः जानन्ति, अद्रि अर्थात् पर्वत, अद्रि अर्थात् पर्वतः। रजतरूपः अद्रिः अर्थात् शुक्लवर्णस्य पर्वतः हिमालयः वा कैलाशः, मुख्यरूपेण कैलाशः गृह्यते। शुक्लरूपः पर्वतः कैलाशः। रजताद्रिशृङ्ग, तस्य शृङ्ग अर्थात् शिखरं। रजत शुक्लवर्णीयः, अद्रि पर्वतः, शुक्लवर्णीयः पर्वतः, शृङ्ग, शृङ्ग अर्थात् शिखरं। रजताद्रिशृङ्ग कैलाशस्य, शुभ्रवर्णीयकैलाशस्य शिखरं निकेतनं, निकेतनम् अर्थात् गृहं। रजताद्रिशृङ्गनिकेतनम् अर्थात् शुभ्रवर्णीयः कैलासः गृहमस्ति यस्य सः तादृशमस्ति मम इष्टः। एवमेव यत्र कुत्रापि न निवसति, परन्तु कैलाशे शिखरे निवसति। कैलाशे अपि मध्ये तिष्ठति वा नीचे तिष्ठति तादृशं न, शिखरे भगवान् शिवः तिष्ठति इति, निवसति। ततः अनन्तरम् अस्ति शिञ्जिनीकृतपन्नगेश्वरं। शिञ्जिनीकृतपन्नगेश्वरम् अर्थात् किं? शिञ्जिनी अर्थात् किम् इति अस्माकं महत् प्रश्नः। शिञ्जिनी अर्थात् किं भवेत्? अस्माभिः तु प्रथमवारं श्रुतं शिञ्जिनी अर्थात् किं। शिञ्जिनी अर्थात् धनुषः या प्रत्यञ्चा भवति। भाषायां वयं प्रत्यञ्चा वदामः। संस्कृतभाषायाम् अपरपर्यायशब्दः अस्ति मौर्वी, ज्यारोहणम् इति शब्दः अपि निर्मितमस्ति अस्माभिः। ज्यारोहणम् अर्थात् प्रत्यञ्चायाः अपकर्षणम्, आकर्षणं प्रत्यञ्चायाः इति ज्यारोहणं। ज्या अर्थात् किं? प्रत्यञ्चा। शिञ्जिनी अर्थात् अपि किं? प्रत्यञ्चा। शिञ्जिनी कृत अर्थात् शिञ्जिनी निर्मिता, ज्या निर्मिता, प्रत्यञ्चा निर्मिता। केन साधनेन? मटीरियल् अपि भवति तत्र, किमपि अस्माभिः निर्माणं कर्तव्यं चेत्। तर्हि शिञ्जिनीकृतपन्नगेश्वर, साक्षात् पन्नगेश्वर वासुकिः, येन प्रत्यञ्चा, वासुकेः प्रत्यञ्चा निर्मिता, वासुकेः ज्या शिञ्जिनी निर्मिता, येन सह, यस्य धनुषः प्रत्यञ्चा वासुकिः अस्ति, तादृशः कोऽस्ति? मम इष्टः शिवः तादृशः अस्ति इति। ततः अनन्तरं किम् अस्ति? अच्युतानलसायकम्। अच्युत अर्थात् भगवान् नारायणः, भगवान् नारायणः इति तु वयं सर्वे जानीमः। अच्युत अनल अर्थात् वह्निः, अनल अर्थात् अग्निः। सायकम् अर्थात् किं? सायकम् अर्थात् बाणाः, शराः, तीक्ष्णभागः यदग्रे भवति तदस्ति सायकम्। भगवतः शिवस्य धनुः किम् अस्ति? सुमेरुपर्वतः। भगवतः शिवस्य गृहं कुत्र अस्ति? कैलाशे, शिखरे। भगवतः शिवस्य धनुषः प्रत्यञ्चा ज्या कः अस्ति? वासुकिः। नागेश्वरः, पन्नगेश्वरः, वासुकिः।
ततः भगवतः शिवस्य धनुषः शराः के सन्ति? अग्निः तथा च नारायणरूपाः शराः भगवतः शिवस्य धनुषि स्थापिताः इति अस्ति भगवतः शिवस्य माहात्म्यं। प्रथमे एव श्लोके वदति मार्कण्डेयः। ततः कथयति क्षिप्रदग्धपुरत्रयम् एतत् सर्वं नीत्वा एतेषां सर्वेषां निर्माणं कृत्वा भगवान् शिवः किं करिष्यति? पर्वतरूपी धनुषं गृहीत्वा ततः वासुकेः ज्या निर्मित्वा तत्पश्चात् एतत् सर्वं गृहीत्वा करिष्यति किम्? एतादृशं विशालकायं धनुषं गृहीत्वा किं करिष्यति? क्षिप्रदग्धपुरत्रयम् अर्थात् किं? क्षिप्र अर्थात् त्वरिततया, क्षिप्र अर्थात् शीघ्रमेव त्वरिततया, दग्ध अर्थात् भस्मीकृतः, भस्मीकृतः, पुरत्रयम्, पुरत्रयम् अर्थात् त्रिपुरासुरतत्त्वरूपाः ये पुरत्रयाः आसन् तेषां क्षिप्र त्वरिततया भस्मीभूतः कार्यः कृतः भगवता शिवेन एतत् सर्वं नीत्वा। इत्यर्थम् आवश्यकता आसीत् सुमेरुपर्वतस्य वासुकीरूपस्य ज्याः तथा च कैलाशे स्थापनस्य का आवश्यकता? कैलाश सर्वोच्चशिखरः भवति, तत्र स्थित्वा एव अन्तरिक्षे ये त्रिपुरासुरः रूपाणि नगराणि सन्ति तेषां वधः तत्र स्थित्वा एव भविष्यति। इत्यर्थम् एतादृशी लीला भगवता कृता। तथा च एवमेव शरैः न भविष्यति, एवमेव शरैः तु तस्य अन्तः न भविष्यति। तर्हि इत्यर्थं तत्र किं कृतम् आसीत्? तत्र नारायणस्य तथा च अनलस्य साहाय्यं गृहीतम् आसीत् इत्यर्थम्। त्रिदिवालयैरभिवन्दितम् इति अपि एकं शब्दमस्ति। त्रिदिवालये किमर्थं वन्दितं शिवः? अस्य त्रिपुरासुरस्य वधः कृतः इत्यर्थं त्रिदिवालैरभिवन्दितम् इति। चन्द्रशेखरम् आश्रये मम किं करिष्यति वै यमः? यमः मम किं वै करिष्यति? न किमपि कर्तुं समर्थः। ततः एकः श्लोकः अस्ति, सदैव श्लोकानन्तरेण सः श्लोकः आगच्छति यत् चन्द्रशेखर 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 पाहि मां, चन्द्रशेखर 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 रक्ष मां। पालने धातुः अस्ति, एवं च रक्षणे धातुः अस्ति इत्यर्थः। ततः अनन्तरं किम् अस्ति? अपरः श्लोकः अस्ति, पञ्चपादपपुष्पगन्धिपदाम्बुजद्वयशोभितं फाललोचनजातपावकदग्धमन्मथविग्रहं भस्मदिग्धकलेवरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः इति अस्ति। पञ्चपादपपुष्पगन्धिपदाम्बुजद्वयशोभितम् एकः एव शब्दः अस्ति, एकः एव शब्दः। तर्हि तत्र किम् अस्ति? पञ्चपादप अर्थात् किम्? के पञ्चपादपाः? तर्हि स्वर्गस्थानि पञ्चवृक्षाणि सन्ति, ते अस्ति अत्र पञ्चपादपाः। तत्र नामानि सन्ति मन्दारं, पारिजातकं, सन्तानवृक्षं, कल्पवृक्षं, हरिचन्दनवृक्षम्। एतेषां समेषां वृक्षाणां पुष्पाणि नीत्वा एकस्मिन् स्थाने स्थापितव्यानि भविष्यन्ति। ततः यादृशी सुगन्ध आगमिष्यति तादृशी सुगन्धः श्रीशिवस्य पदयुग्मयोर्मध्ये आगच्छति इति मार्कण्डेयेन द्वितीयश्लोके उक्तं। शनैः साररूपेण कथयामि यत् पञ्चपादप पुष्प गन्धि पदाम्बुजद्वय शोभितं। तथा च देवाः किं कुर्वन्ति? महादेवं प्रति यदा यदा आगमिष्यन्ति तदा तदा एतेषां पञ्चपादपानां भिन्नानि पुष्पाणि नीत्वा महादेवस्य पदयोर्मध्ये पुष्पाणि स्थापयित्वा तस्य आशीर्वादं गृह्णन्ति। देवाः सर्वे तस्य आशीर्वादं गृह्णन्ति इति तत्र लिखितमस्ति श्लोके, भावः अस्ति। ततः अनन्तरं कथितमस्ति फाललोचन जातपावक दग्ध मन्मथ विग्रहम्। फाललोचन जातपावक दग्ध मन्मथ विग्रहम्। फाल अर्थात् किं? ललाटस्य मध्ये यत् अत्र स्थानं भवति तत् कथ्यते फालम्। फाललोचन, भगवतः शिवस्य फालस्थाने लोचन आसीत्, नेत्रम् आसीत् इत्यर्थं कथ्यते फाललोचन। फाललोचन जात अर्थात् फाललोचनेन जातः उत्पन्नः। फाललोचनेन उत्पन्नः किम् उत्पन्नः? पावक,
भगवतः शिवस्य नेत्रेण तृतीयनेत्रस्य अन्तर्स्थितः पावकः उत्पन्नः। किमर्थम् उत्पन्नः? पावकदग्धमन्मथविग्रहं, पावकेन मन्मथस्य विग्रहं दग्धः, भस्मीकृतः। मन्मथः अर्थात् कः? मन्मथः अर्थात् मनो मथनाति विकरोतीति यः सः मन्मथः। अस्माकं मनसि विकारान् यः स्थापयति सः मन्मथः। कामदेवः एव मन्मथ नाम्ना ज्ञायते। तस्य कार्यमेव इति एव अस्ति मन्मथ। तर्हि मन्मथस्य भस्म कया रीत्या भविष्यति? कारणं मन्मथ तु तत्त्वमस्ति इत्यर्थमत्र स्पष्टता कृता अस्ति। मन्मथ विग्रहं, दग्ध मन्मथ विग्रहं, तस्य देहरूपः महादेवेन भस्मीकृतः। कामदेवस्य देहरूपः महादेवेन भस्मीकृतः। सा कथा अस्माभिः श्रूयते इत्यर्थम् अधुना अत्र न ग्रहीष्यामः। तत्र कथितमस्ति भस्मदिग्धकलेवरं भवनाशनं भवमव्ययं। भस्मदिग्धकलेवरं, भस्मना दिग्ध, दिग्ध अर्थात लेपित, लिप्त, भस्मना दिग्ध कलेवरम, कलेवरम अर्थात शरीरम, भवनाशनम अर्थात भव अर्थात अत्र लक्षणया किं ग्रहीतव्यमस्ति? भव अर्थात संसारस्य दुःखानि। भव अर्थात संसारस्य नाशनं, नाशकः तु अस्ति एव, परन्तु लक्षणया संसारस्य दुःखानि इति ग्रहीष्यामः चेत् वरं। भवनाशनं भवमव्ययं, भवमव्ययम् अर्थात भवे अव्ययम, संसारे एकमात्र यः अव्ययम् अस्ति। अव्ययम् अर्थात् किम्? अस्माभिः वैयाकरणानां मनसि तु पुनः श्लोकः आगमिष्यति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्नव्येति तदव्ययम्। तत्सर्वं न गृहीतव्यं, केवलम् अन्तिमपादं यदस्ति तद् ग्राह्यमत्र। यन्न व्येति तदव्ययम्, यस्य नाशः न भवति तदव्ययम्। तादृशः भगवान् शिवः, यस्य कदापि संसारे नाशः न भविष्यति, तादृशः। चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः इति तु समानमेव अस्ति अन्तिमा पङ्क्ति। ततः अनन्तरं कथितमस्ति यत् मत्तवारणमुख्यचर्मकृतोत्तरीयमनोहरं पङ्कजासनपद्मलोचनपूजिताङ्घ्रिसरोरुहं देवसिन्धुतरङ्गशीकरसिक्तशीतजटाधरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। अत्र किम् उक्तमस्ति? मत्त अर्थात् उन्मत्त, यस्य मानसिकी स्थिति सम्यक् नास्ति, तादृशः वारण। वारण अर्थात् गजः। वारण अर्थात् किं? गजः, हस्ति। मत्तवारण मुख्यचर्म, तादृशस्य मारितस्य गजस्य, मत्तगजस्य चर्म अस्ति, तस्य उपयोगः कया रीत्या महादेवेन कृतमस्ति तद् वर्णितमस्ति अत्र। कृतोत्तरीयम्, उत्तरीयम्, उत्तरीयभागे यद् वस्त्रम् अस्माभिः धार्यते तादृशम् उत्तरीयं महादेवस्य केन साधनेन निर्मितम् इति तर्हि वर्णितमस्ति गजस्य चर्मणा, गजस्य चर्मणा इति। तर्हि अत्र किम् अस्ति? अस्माभिः तादृशः विचारः आगच्छति यत् महादेवेन तु किं कृतं? हिंसा कृता। गजस्य मारणं कृत्वा तस्य चर्म किमर्थं गृहीतव्यं? तर्हि तत्र तादृशं नास्ति, तत्र विशेषणं प्रयुक्तमस्ति मत्तः। मत्तः अर्थात् उन्मत्तः, यस्य मानसिकी स्थितिः सम्यक् नास्ति। यस्य मानसिकी स्थितिः सम्यक् नास्ति सः मनुष्येषु भवेत् वा प्राणिषु भवेत्, सः स्वयं तु न जीवति यथा तथ्येन, परन्तु अन्येषां जीवनमपि विकरोति। इत्यर्थं भगवता किं कृतं भवेत्? स्वस्य भक्तानां रक्षणाय, स्वस्य भक्तानां जीवने शान्तिः एव भवेत् इत्यर्थं तस्य उत्तरोत्तरीयं कृत्वा स्वेन शरीरेण धृतम् इति। तर्हि तत्र कथयति मनोहरं, मत्तवारण मुख्यचर्म कृतोत्तरीय मनोहरम्। एतादृशः स्वरूपः अपि मनोहरं दृश्यते यदा अस्माकं दृष्टिः भक्तस्य भविष्यति। भक्तस्य दृष्ट्यां किम् अस्ति अमनोहरं? सर्वं भक्तस्य दृष्ट्यां वृक्षः पश्यति वा वृक्षशायिका पश्यति चेत् मनोहरत्वमेव दृश्यते। तर्हि तत्र पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहं,
पंकजासन पद्मलोचन पूजितांघ्रि सरोरुहम एकः शब्दः अस्ति इति पंकजासन पद्मलोचन पूजितांघ्रि सरोरुहम। पंकजासन अर्थात ब्रह्मा। पंकजासन पंकस् किमस्ति कमलस्थः इति अपि शब्दः प्रयुज्यते, पद्मस्थः इति अपि प्रयुज्यते। इति पंकजासन इति ब्रह्मा, पद्मलोचन इति विष्णुः। पद्मलोचन इति विष्णुः। पद्म इव लोचनानि यस्य सः विष्णुः पद्मलोचनः इति समासविच्छेदः तत्र भवति, तत्र न गन्तव्यम् अस्माभिः, अन्यथा तु पद्मलोचन पूजितांघ्रि सरोरुहम। ब्रह्मणा तथा च विष्णुना पूजितं, किं पूजितं? अंघ्रिः। अंघ्रिः, अंघ्रिः अर्थात् पादयुग्मं, चरणम् इति। केषां चरणं? महादेवस्यैव। तर्हि ततः अनन्तरं कथयति, अत्र भावः किम् आसीत्? ब्रह्मणा विष्णुना च महादेवस्य पादपूजनं क्रियते इति भक्तरूपेण इति भावः अस्ति। देवसिन्धुतरङ्गशीकरसिक्तशीतजटाधरं, देवसिन्धुतरङ्गशीकरसिक्तशीतजटाधरं, देवसिन्धु गङ्गा, देवसिन्धु कास्ति? गङ्गा। देवसिन्धु तरङ्ग, गङ्गायाः तरङ्गः प्रवाहः। शीकर, शीकर अर्थात् किं भविष्यति? अस्माभिः तु तत्र किमस्ति प्रश्नः भवति, कारणं शीकरः अर्थात् किं? तर्हि वयं कथितुं शक्यामः यत् जलतरलक्षेपणं, जलतरलक्षेपणम् अर्थात् शीकरः। भाषायां गुर्जरभाषायां वयं वदामः यत् छाटा, छाटा आवेशे जलतरलक्षेपणम् इति। तर्हि तत्र आगच्छति शीकरः अर्थात् गङ्गायाः जलस्य तरलस्य क्षेपणम् इति देवसिन्धुतरङ्गशीकर इति अभवत्। ततः अनन्तरम् अस्ति सिक्तशीतजटाधरं। सिक्तशीतजटाधरं, सिक्त अर्थात् किं? सिक्तस्य सामान्य अर्थः भवति आर्द्रः, विशेषः अर्थः अत्र भविष्यति प्रक्षालितः। गङ्गायाः जलेन प्रवाहेण येषां केशाः, येषां जटा प्रक्षालिता आसीत्, तादृशः मम इष्टः अस्ति। एवमेव नूतनानि साधनानि नीत्वा स्वस्य केशस्य प्रक्षालनं मम इष्टः न करोति। गङ्गायाः जलेन एव मम इष्टः स्वस्य केशस्य प्रक्षालनं करोति। तर्हि सिक्तः अर्थात् आर्द्रः प्रक्षालितः। सिक्त इत्यनेन श्लोकः आगच्छति मनसि। अग्निपुराणे एकः श्लोकः अस्ति, वायुपुराणेपि अस्ति, तद् मनसि आगच्छति यत् एको मुनिः कुम्भकुशाग्रहस्तः आम्रस्य मूले सलिलं ददाति, आम्राश्च सिक्तः पितरश्च तृप्तः, एका क्रिया द्व्यर्थकरी प्रसिद्धा। तर्हि आगतम् इति इत्यर्थम् उक्तः श्लोकः अयम्। इति किं भावः आसीत् श्लोके? यत् चैत्यपूर्णा जटा धृता येन सह इष्टः शिवः मम आश्रयः अस्ति। अत्र किं कृतमस्ति? यत् उत्तरीयरूपेण गजस्य चर्मः अस्ति, ब्रह्मा विष्णु साक्षात् येषां पूजनं पादपूजनं करोति, यस्य जटायाः प्रक्षालनं गङ्गायाः जलेनैव भवति, एवं च यस्य जटा शैत्यपूर्णा भवति, तादृशः मम इष्टः अस्ति इति अत्र भावः अस्ति। ततः अनन्तरं श्लोकः आगच्छति। कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुतवैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादपं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। कुण्डलीकृतकुण्डलीश्वरकुण्डलं वृषवाहनम् अतीव क्लिष्टतरं केषां कृते? येषाम् उपरि गुरोः कृपा नास्ति तेषां कृते। कुण्डलीकृतकुण्डलीश्वर, कुण्डलीकृत च्विप्रयोगः अस्ति अत्र। किमस्ति च्विप्रयोगः? कुण्डलीकृत अर्थात् यत् साधनं कुण्डलं भवितुं नार्हः तत् साधनं कुण्डलीकृतः येन। अकुण्डलस्वरूपः साधनः कुण्डलीकृतः। किं तत् साधनं? कुण्डलीकृत कुण्डलीश्वर। कुण्डली इत्यस्य एकः अर्थः भवति सर्पः, सर्पेश्वरः, नागेश्वरः, वासुकिः, अथवा तु अस्माभिः शेषनाग अपि ग्रहीतुं शक्यते, यत्किमपि ग्रहीष्यामः, परन्तु वासुकी भवेत् वरम् इति। कुण्डलीकृतकुण्डलीश्वर, कुण्डलीश्वरं कुण्डलीकृतः शिवः, कुण्डलरूपेण
सर्पान् धारयति इति अत्र भावः अस्ति। कुण्डलीकृतकुण्डलीश्वर कुण्डलं, कुण्डलं कीदृशम् अस्ति? कुण्डले कीदृशे स्तः शिवस्य? तर्हि कुण्डलीश्वरस्वरूपः। कुण्डलीश्वर कीदृशः अस्ति? यत् कुण्डलीकृत, कुण्डलं सदृशं नास्ति कुण्डलीश्वर नागः, परन्तु कुण्डलीकृतः अस्ति इति। नारद वृषवाहनम् अर्थात् नन्दीशः, नन्दीशः नारदादि मुनीश्वरस्तुत वैभवम्, यस्य वैभवः कीदृशः अस्ति? नारदादि मुनीश्वरस्तुत, नारदादि मुनयः ये सम्पूर्णं विश्वं विचरति तादृशैः मुनिभिः अपि अस्य वैभवः स्तुतः, एतादृशः मम इष्टः। तथा च भुवनेश्वरं, सम्पूर्णस्य अखिलस्य भुवनस्य ईश्वरः मम इष्टः इति। अन्धकान्तकमाश्रितामरपादपं शमनान्तकम्, अन्धकासुरस्य अन्तकः मम ईश्वरः। अन्धकान्तकम् आश्रितामरपादपम्, अन्धकः कीदृशः आसीत्? अन्धकासुरः कीदृशः आसीत्? सः कल्पवृक्षस्य इच्छुकः आसीत्। आश्रितः अमरपादपं, देवानां वृक्षं कल्पवृक्षम् इति। अमरपादप अर्थात् कल्पवृक्षं, कल्पवृक्षस्य इच्छुकः अन्धकासुरः अन्तीकृतः येन सः मम इष्टः इति। शमनान्तकं, शमनान्तकम् अर्थात् किम्? शमन अर्थात् किं भवति? शमन अर्थात् भवति अन्त एव। एवं च अन्तकम् अर्थात् किं ग्रहीतव्यं? तर्हि अन्तकं तत्र अन्धकासुरस्य अन्तकं तत्त्वम् अन्तकं कृतं, तथा च तस्य तत्त्वस्य शमनमपि कृतम्। असुराणां जीवनम् अन्तर्भूतः तु भवति, तेषां मरणं तु भवति, परन्तु तेषां पुनरुत्पादनं भवति, तादृशं न कृतं। शमनान्तकं, सम्पूर्णरीत्या तस्य विच्छेदः कृतः इति कदाचित् भावः वर्तते इति। ततः अनन्तरम् अस्ति श्लोकः, यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतचारुवामकलेवरं श्वेडनीलगलं परश्वथधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। मम किं करिष्यति वै यमः अर्थात् यक्षराजसखं मम इष्टः कुबेरस्य, यक्षराज अर्थात् कुबेरः, कुबेरस्य सखा अस्ति मम इष्टः यक्षराजसखं। सखा इति शब्दस्य सखं कया रीत्या भवति चेत् सखा शब्दस्य समासान्ते टच् प्रत्ययः भवति इत्यर्थं सखं भवति। तर्हि भगाक्षहरम् अपरं शब्दमस्ति भगाक्षहरं। भग अर्थात् सूर्यदेवः, सूर्यदेवस्य अक्षम् अर्थात् सूर्यदेवस्य चक्षुः हृतं येन सह मम इष्टः। किमर्थं सूर्यदेवस्य चक्षुः हृतं? सूर्यदेवेन किं कृतमासीत्? तर्हि तत्र कथा आसीत्, ब्रह्मवैवर्तपुराणस्य गणेशखण्डे कथा आगच्छति यत् अहङ्कारस्य वशी सूर्येण माली तथा सुमाली नाम्नोः असुरयोः उपरि आक्रमणं कृतमासीत्। तौ शिवभक्तौ आस्ताम्, माली तथा सुमाली तौ शिवभक्तौ आस्ताम्। तयोः रक्षणाय शिवेन त्रिशूलेन सूर्यस्योपरि प्रहारः कृतः, तत्र तस्य चक्षुच्छेदः जातः इत्यर्थं विशेषणम् उपयुक्तमस्ति भगाक्षहरम्। युद्धे स्वभक्तानां रक्षणाय तु गच्छति एव, भक्ता यादृशाः भवन्ति तादृश इत्यर्थमेव वक्रोऽपि चन्द्रः सुस्थिरायते तत्र इत्यर्थमस्ति। भुजङ्गविभूषणम् अर्थात् किं? भुजङ्गाः एव विभूषणं यस्य सः भुजङ्गविभूषणं, नास्ति अन्य कोऽपि अलङ्कारः तत्र इत्यर्थं। शैलराजसुता परिष्कृतचारुवामकलेवरम्, अतीव सुन्दरतमः शब्दः अस्ति अत्र। शैलराजसुता परिष्कृतचारुवामकलेवरम् एकः शब्दः। शैलराजसुता, शैलराज अर्थात् हिमवान्, हिमालयः हिमाचलः इति सर्वैः शब्दैः हिमवान् ज्ञायते। शैलराजसुता, शैलराजस्य सुता माता पार्वती, माता उमा, माता अपर्णा। शैलराजसुता परिष्कृत, तया सुतया परिष्कृत अर्थात् शोभनीकृतः। किं शोभनीकृतः? परिष्कृतः अर्थात् चारुवामकलेवरम्,
शोभनीकृतः इति उक्तं। किम् उक्तं? शोभनीकृतः तया सुतया पार्वत्या उमया अपर्णया शोभनीकृतः शिवः। परन्तु शिवः अपि एवमेव नासीत्। तस्य अपि कलेवरं कीदृशम् आसीत्? चारुवामकलेवरं। तस्य शिवस्य अपि कलेवरं चारु आसीत्। चारु अर्थात् सुचारु, सम्यक्, मनोहरं। चारु वामकलेवरं। तस्य चारुकलेवरस्य वामभागः शैलराजतनया शैलराजसुतया परिष्कृतः आसीत्। अर्थात् माता पार्वती भगवान् शिवस्य अर्धाङ्गिनी भूता आसीत् इति भावः अत्र अस्ति। तर्हि किम् अस्ति ततः अनन्तरं क्ष्वेडनीलगलं परश्वथधारिणं मृगधारिणम् इति अस्ति। परश्वधधारिणं मृगधारिणं। क्ष्वेड अर्थात् विष। क्ष्वेड इत्यस्य अर्थः भवति विष। विष क्ष्वेड नीलगलं। विषेण विषप्रभावेण नीलवर्णी गलस्थानम् अर्थात् ग्रीवास्थानं जातं यस्य सः क्ष्वेड नीलगलः तम अहम आश्रये इत्यर्थं क्ष्वेड नीलगलं शिवं चंद्रशेखरम अहम आश्रये इति उक्तमस्ति तत्र। परश्वध अर्थात् कुठारः। परश्वध अर्थात् कुठारः परशु। परशु इति अस्माभिः ज्ञायन्ते, कारणं ब्राह्मणाः सन्ति इत्यर्थं परशुरामः तु मनसि आगच्छति इत्यर्थं परशुः कुठारम् इति। परशुधारिणम् अस्ति कः? मम इष्टः। मृगधारिणम् अस्ति कः? मम इष्टः। मृगं धरति। यदि दक्षिणात्यप्रदेशेषु अस्माकं गमनं भवेत् चेत् तत्र शिवस्य विग्रहः मृगधारिणम् अस्ति। मृगधारिणः विग्रहः तत्र दृश्यते। किमर्थं मृगं धरोति इति प्रश्नः आगच्छति मनसि। मृगम् इत्यर्थं धरोति यत् मृगः मनसः चञ्चलतायाः स्वरूपः अस्ति। तर्हि कथयति यत् मम मनसः या चञ्चलता आसीत् सा तु मया स्वहस्ते धृता, अधुना त्वं भक्तः अस्ति इत्यर्थं तव मनसः या चञ्चलता अस्ति सा चञ्चलता त्वं स्वस्य हस्ते धरोतु। मम चञ्चलता अपि मया हस्ते धारयितव्या अस्ति चेत् भवतः चञ्चलता कया रीत्या अहं ग्रहीष्यामि। तथा च अन्यः अपि एकः अर्थः अस्ति मृगधारिणम् इत्यस्य। मृगं धारयति अर्थात् निर्बलतमः यः पशुः अस्ति, निर्बलतमा या योनिः अस्ति, तं शिवः स्वस्य बालसदृशः स्वहस्तयोर्मध्ये धरति इति पर मृगधारिणं। पशुपतिः अस्मि अहम् इति प्रमाणं दातुं मृगधारिणम् इति पदं प्रयुज्यते तत्र। ततः अनन्तरम् उक्तमस्ति भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं भुक्तिमुक्तिफलप्रदं सकलाघसङ्घनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। भेषजं भवरोगिणां। भवरोगिणाम् अर्थात् किं? भवस्य रोगः दुःखानि। भवरोगिणां भवस्य रोगः येषु नरेषु अस्ति ते सन्ति भवरोगिणः। तेषां भवरोगिणां किम् अस्ति शिवः? भेषजम् अर्थात् संसारेण तप्तानां प्रतप्तानां मनुष्याणाम् एकमेव औषधमस्ति शिवः इति अत्र उक्तमस्ति। अखिलापदामपहारिणम्। अखिलापदामपहारिणम्। अखिल आपदा अपहारिणम्। सर्वासाम् आपत्तीनाम् अपकर्षणम् अपहारणं यः करोति सः शिवः इत्यर्थम् उच्यते। हरति यः सः हरः। समृद्धिं न हरति। सुवर्णस्य नास्ति तस्मै इच्छा, परन्तु तत्र किम् अस्ति? हरः अर्थात् दुःखानि हरति इत्यर्थं हरः। हरिः अर्थात् दुःखानि हरति इत्यर्थं हरिः इति। ततः अनन्तरं किं कृतमस्ति? दक्षयज्ञविनाशनं। तत्र तु कापि शङ्का नास्ति। दक्षस्य यज्ञस्य विनाशं करोति यः सः क्रियते येन स तया तत्र विशेषणं प्रयुज्यते दक्षयज्ञविनाशनम् इति। त्रिगुणात्मकं त्रिविलोचनं। त्रिगुणात्मकं त्रिविलोचनम् अर्थात् किं? त्रिगुणात्मकं शिवे शिवस्य तत्त्वे केवलम् एकस्य गुणस्य रजसः वा तमसः प्राधान्यता नास्ति।
त्रयाणां गुणानां सामान्यावस्था अस्ति शिवे, कारणं सः परमात्मस्वरूपः अस्ति। तथा उक्तमस्ति त्रिविलोचनं। त्रिलोचनम् इति अपि वक्तुं शक्यते। त्रिलोचनं त्रिलोचनम् इति अपि वक्तुं शक्यते। किमर्थम् उक्तं मार्कण्डेयेन त्रिविलोचनम्? अर्थात् महादेवस्य नेत्राणि विशिष्टानि आसन् इत्यर्थं त्रिविलोचनं, विशिष्टं लोचनं त्रिविलोचनम् इति अस्ति। एकः उपसर्गः अपि एकः शब्दः अपि विचारपूर्णरीत्या अत्र प्रयुक्तमस्ति इत्यर्थं क्लिष्टः अस्ति। ततः अनन्तरं कथितमस्ति भुक्तिमुक्तिफलप्रदं, भुक्तेः मुक्तेः च फलं प्रदास्यति प्रददाति यः सः शिवः। भुक्तिमपि ददाति। रावणाय किं दत्तं भगवता शिवेन? सुवर्णलङ्का दत्ता। तथा च मार्कण्डेयाय किं दत्तं? तर्हि मुक्ति दत्ता। भुक्तेः अपि दाता अस्ति, मुक्तेः अपि दाता अस्ति, सः शिवः अस्ति। एवमेव का मुक्ति दास्यति भुक्ति न दास्यति, भुक्ति दास्यति मुक्ति न दास्यति, तादृशं नास्ति। तर्हि ततः अनन्तरं किं कथयति? सकलागसङ्गनिबर्हणम्, अप्रतीमशब्दः अस्ति अयं। सकलागसङ्गनिबर्हणं, सकलागसङ्गनिबर्हणं। सकलः अघः, अघः अर्थात् पापानि, अघः अर्थात् पापानि। समेषां पापानां यः समूहः अस्ति, सकलागसङ्घ, सङ्घ अर्थात् समूहः, समेषां पापानां समूहः। निबर्हणं, निबर्हणम् इत्यस्य अर्थः किं भविष्यति? समेषां पापानां मारणं, मारणं यः करोति समेषां पापानां, सः अस्ति शिवः, समेषां पापानां मारणं करोति इत्यर्थः। ततः अनन्तरं श्लोकः आगच्छति। भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात् परमप्रमेयमनुत्तमं सोमवारिनभोहुताशन सोमपानिलखाकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः इति। किमस्ति तत्र? भक्तवत्सलम्। अधुना शनैः गच्छामः। भक्तवत्सलम् अर्चितं निधिमक्षयं हरिदम्बरं। भक्तवत्सलम् अर्थात् किं? भक्तवत्सलम् अर्थात् किं? भक्तेषु वत्सलः। वत्सलः इति शब्दस्य अर्थः भवति स्नेहयुक्तः, परन्तु व्याकरणदृष्ट्या अस्य स्पष्ट अर्थः न दृश्यते कुत्रापि। मया पठितं, शोधितमपि, परन्तु नास्ति तत्र एतादृशं प्राप्तं स्पष्टतया। वत्सलम् अर्थात्, वत्स अर्थात् किं? वत्स अर्थात् गौः, नूतना गौः अर्थात् वत्स, नूतनः गौबालः इति वत्सः। वत्सवत् अस्मान् लाति, अस्माकं ग्रहणं करोति यः सः वत्सलः। बहु सम्यक् अर्थः प्राप्तः। कारणं किं? तत्र गुरुकृपा एवं च परमात्मनः अहेतुकी कृपा। वत्सलं, वत्सवद् अस्मान् गृह्णाति, अस्मान् लाति इति वत्सलः। तर्हि तत्र अस्ति भक्तेषु वत्सलः अर्थात् स्नेहयुक्तः यः अस्ति तादृशः अस्ति मम इष्टः। ततः अनन्तरम् अस्ति अर्चितम् अर्थात् अर्चनं कृतम्, अर्चनाय अभीष्टम् इति अर्चितम् इति अपि गृह्यते तत्र। निधिमक्षयं, यः अस्माकम् अक्षयनिधिः अस्ति, तादृशः अस्ति मम इष्टः। निधिमक्षयं। हरिदम्बरं, हरितपीतवर्णानि वस्त्राणि धृतानि सन्ति, सः इष्टः मम शिवः। ततः अनन्तरं कथितमस्ति सर्वभूतपतिं। सर्वभूतपतिम् अर्थात् किं? सर्वेषां भूतानां पति, पति अर्थात् पालनकर्ता, सः शिवः इति। ततः अनन्तरम् अस्ति परात् परम्, उच्चतरतोपि उच्चतरः, परात् परः, सर्वश्रेष्ठपदमासीनः यः अस्ति सः परात् परः इति। अप्रमेयम्, अप्रमेयम् अर्थात् किं? व्याकरणदशायां तु उच्यते प्रमातुं ज्ञातुम् असमर्थः, प्रमातुं ज्ञातुं वा अशक्यम् इति अप्रमेयं। परन्तु सामान्य भाषायां यदि वक्ष्यामः चेत् अस्ति यस्य तत्त्वं सा एवमेव न ज्ञायते,
यस्य तत्त्वं ज्ञाने नागच्छति तादृशः अप्रमेयः। ततः अनन्तरमस्ति सोमवारी जभूहुताशन सोमपा नीलखाकृतिम्। अर्थात सोम वारिज भू हुताशन सोमपा नीलकाकृतिम्। अर्थात किम् अस्ति अत्र? नीलखाकृतिं सोमः अर्थात चंद्रः, वारिः वारी अर्थात जलम, नभो अर्थात आकाशः आकाशतत्त्वं। तत्र नभोः इत्यत्र आकाशतत्त्वेन अपि वारिज इत्यत्र पाठभेदः अस्ति, तत्र पृथ्वेः ग्रहणमपि भविष्यति। नभो हुताशन अग्नितत्त्वं, सोमपा नीलखाकृतिं, सोमपा अर्थात यः सोमपानं करोति तादृशः अर्थः दृश्यते अत्र। सोमपा अर्थात यः सोमपानं करोति। यस्य अर्थात चंद्रस्वरूपः, अग्निस्वरूपः, पृथ्वीस्वरूपः, जलस्वरूपः, व्योमस्वरूपः अस्ति मम इष्टः शिवः। सोमपा इत्यत्र सोमपानं करोति इति तु अस्माभिः गृह्यते सर्वदा। सोमपानं करोति, सोमस्य अर्थः कैश्चित् जनैः मदिरा इत्यपि क्रियते, परन्तु सोमपा इत्यस्य अर्थः सोमं पालयति इति किमर्थं न भविष्यति? सोमपानं करोति तादृशं नकारात्मक अर्थम् एव किमर्थम् अस्माभिः ग्रहीतव्यः? सोमपा अर्थात सोमं पालयति यः सः सोमपा इति अर्थमपि ग्रहीष्यते। तथा च मार्कण्डेयेन सोमपा अर्थात सोमं पालयति इति एव अर्थः मार्कण्डेयाय अभीष्टः अस्ति, मार्कण्डेयाय शोभते, अर्थात सोमं पालयति। पंचतत्वरूपः कथ्यते, कुत्रचित् अष्टमूर्तिरूपः अपि शिवः कथ्यते। सः शिवः सोमं पालयति यया रीत्या सोमं मृत्योः रक्षणं करोति, मृत्युतः रक्षणं करोति सोमस्य, तयैव रीत्या शिवः मम अपि रक्षणं करिष्यति इति अस्ति मम दृढाश्रयविश्वासः इति तत्र उक्तमस्ति। ततः अस्ति विश्वसृष्टिविधायिनं पुनरेव पालन तत्परं संहरन्तमथ प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्ति महर्निशं गणनाथयूथसमाकुलं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। विश्वसृष्टिविधायिनं, सम्पूर्णस्य विश्वस्य सृष्टेः विधानं येन कृतः, विश्वसृष्टिविधायिनं तादृशः सामान्य अर्थः ग्रहीष्यामः। ततः अनन्तरम् अस्ति पुनरेव पालन तत्परं। पुनरेव पालन तत्परम् अर्थात विश्वस्य सृष्टि तु कृता, ततः अनन्तरं पालन तत्परमपि अस्ति शिवः। यदा चातुर्मासे भगवान् नारायणः शयने गच्छति, योगनिद्रायां गच्छति, तदा शिवः एतादृशं न कथयति यत् मया तु सृष्टेः बीजं तु रोपितमस्ति, अधुना अहं पालनं न करिष्यामि। न, यदा नारायणस्य शयनसमयः, योगनिद्रायाः समयः भवेत्, तदा शिवः अपि श्रावणमासे आगत्य एकमासात्मकं सृष्टेः सञ्चालनं स्वीकरोति। संहरन्तमथ प्रपञ्चमशेषलोकनिवासनं, संहरन्तमथं, संहारकः अपि तु अस्ति एव शिवः निःशङ्करूपेण। संहरन्तम् अस्ति मम ईशः, संहरन्तं चन्द्रशेखरम् आश्रये, द्वितीया अस्ति तत्र। संहरन्तम् अथ प्रपञ्चमशेष लोकनिवासनम्। अथ अर्थात अधुना, अथ अर्थात अधुना, यदा प्रपञ्चः अर्थात किं? यदा सृष्टेः, सम्पूर्णस्य सृष्टेः यत्किमपि यः कः अपि प्रपञ्चः अस्ति तस्य सर्वस्य किं भवति? जलेन नाशः भवति इति कथ्यते, नाशः। तर्हि संहारकार्यस्य अनन्तरं प्रपञ्चमशेषलोकनिवासनं, संहारकार्यं यदा भविष्यति ततः संहारकार्यस्य अनन्तरं शिवः कुत्र निवसति? संहारं करोति तर्हि कैलासस्य अपि संहारं भवति, सर्वस्य स्थानस्य संहारं भविष्यति, क्षीरसागरस्य अपि भविष्यति। तर्हि शिवः, हरिः, ब्रह्मा कुत्र निवसन्ति? तर्हि तत्र वर्णितमस्ति अशेषलोकनिवासिनं, यत्र किमपि शेषं नास्ति तादृशे लोके, अर्थात त्रयः एव। अहं तु तादृशं विचारयामि, अत्र शिवस्य वार्ता अस्ति, परन्तु अहं विचारयामि ते त्रयः एव
भगवत्स्वरूपः भगवत्तत्त्वानि त्रयः एव अशेषलोके निवसन्ति। अशेषलोक अर्थात् किं, यत्र किमपि शेषमेव नास्ति। तत्र अस्माभिः उच्यते यत् भाषायाम् उच्यते काडु डिबांशे, किमपि न दृश्यते, न तारकं दृश्यते, न सूर्यः किं दृश्यते, तत्र तारकमपि न दृश्यते। केवलं यद् अन्धकारः अस्ति तत्र शिवः ब्रह्मा विष्णु च निवसति इति अपि अस्माभिः अत्र सङ्केतः कृतः अस्ति। क्रीडयन्ति महर्निशं गणनाथयूथ समाकुलं। क्रीडयन्ति अहर्निशं, सः शिवः अस्ति, परात्पर गुरुः अस्ति, परब्रह्म अस्ति, तथापि सः इति न विस्मरति यत् मया क्रीडनीयं, मया क्रीडा कर्तव्या इति न विस्मरति। तस्य मनसि तस्य हृदये अहं नास्ति यत् अहं तु गुरुः अस्मि, अहम् आदिगुरुः अस्मि, अहं परात्परः अस्मि, तर्हि अहं किमर्थं क्रीडां करोमि, नृत्यं करोमि। तर्हि तत्र लिखितमस्ति यत् अहर्निशं, दिवापि रात्रौपि सः क्रीडां तु करोति एव। तर्हि अस्माभिः विचारणीयं यत् सः कीदृशी क्रीडा क्रीडति, तर्हि तद् विचारणीयं न भवति। वयमेव तस्य क्रीडनियन्त्राः, अस्मान् एव क्रीडनियन्त्रावत् अत्रतः अत्र स्थापयति, अत्रतः अत्र स्थापयति। अधुना जामनगरे अस्ति, गच्छतु, 25तमे दिनाङ्के तं भवता सोमनाथं गन्तव्यमस्ति। तर्हि अस्मान् यदा किं चोसर् मध्ये, चोसर् नाम्नः क्रीडा अस्ति, द्यूत, यदा द्यूत मध्ये अयं सिंहः अत्र उत्थाय अत्र स्थापितः, तादृशमेव अस्माकं स्थापनम् अत्र उत्थाय अत्र करोति सः। वयमेव तस्य क्रीडनीयकं, शिवस्य क्रीडनीयकानि वयमेव सन्ति इत्यर्थम् अहर्निशं क्रीडन्ति अस्माभिः साकं, परन्तु तादृशं क्रीडनम् अस्माभिः साकं न भवति। एवमेव यद् अस्माकं कृते उचितमस्ति, कल्याणकारी अस्ति, तदेव क्रीडनीयकं रूपेण सः क्रीडति इति कारणं शिवमस्ति, एवमेवं तु नास्ति। तर्हि कथितमस्ति गणनाथयूथ समाकुलं। गणनाथ, गणानां नाथः अस्ति, गणानां नाथः अस्ति, गणनाथ यूथ, यूथ अर्थात् किम् अस्ति, समूहः। समाकुलं, गणानां नाथः अस्ति, तथापि सः गणेषु, गणस्य समूहे मध्ये स्थित्वा निवसति। तादृशं न यद् अहम् अधिपति अस्मि इत्यर्थं त्वं गच्छतु, तक्रं नयतु, त्वं गच्छतु, मिष्टान्नं नयतु, तादृशं न। अहं गणाधिपतिः अस्मि, परन्तु गणाः मम मित्राणि, तादृशमेव सः तिष्ठति इति भावः मया दृश्यते अत्र। ततः अनन्तरम् अन्तिमा पङ्क्तिः वर्तते यत् चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः। ततः अनन्तरं शिवरहस्ये तु न दत्ता अस्ति फलश्रुति, परन्तु अन्येषु ग्रन्थेषु फलश्रुति दृश्यते इत्यर्थम् अस्माभिः अन्तिमश्लोकरूपेण फलश्रुतिः साक्षात् वयं ज्ञास्यामः। मार्कण्डेयस्तुतिं श्रुत्वा लिङ्गान् निर्गत्य शङ्करः नीलकण्ठो विरूपाक्ष कपर्दधृतचन्द्रकः। अत्र किम् अस्ति, फलश्रुतेः पूर्वम् आगच्छति एकः श्लोकः। मार्कण्डेयस्तुतिं श्रुत्वा लिङ्गान् निर्गत्य शङ्करः। मार्कण्डेयस्य स्तुतिं श्रुत्वा शङ्करः लिङ्गात् बहिरागतः, लिङ्गान् निर्गत्य शङ्करः, स्वतः शङ्करः उत्पन्नः जातः। यथा नृसिंहावतारः स्तम्भात् जायते, तदैव लिङ्गात् शङ्करस्य उत्पत्तिः जाता। नीलकण्ठो विरूपाक्ष कपर्दधृतचन्द्रकः, कपर्दधृतचन्द्रकः। नीलकण्ठः, विरूपाक्षः, कपर्दः, धृतचन्द्रकः, चन्द्रधृतः अस्ति तेन इति वर्णनमस्ति तत्र। शूलहस्तो महादेव उच्चैर्घोषेण वेगितः। शूल, त्रिशूलः, हस्ते धृतः इत्यर्थं शूलहस्तः, शूलहस्तः महादेवः उच्चैर्घोषेण वेगितः। उच्चैः रवैः, उच्चैः घोषैः वेगवती वाण्या उक्तं। किम् उक्तं? शम्पाकोटिमहारावैः भीषयस्तं यमं तदा। यमं भीषयन्ति, महादेवः यमं भीषयति, भीषयति अर्थात् भयमुत्पादयति इति भीषयति भवति धातुः। तर्हि किं भीषयति? यदि मार्कण्डेयस्य स्पर्शः भवता भविष्यति चेत् अहं भवते श्रापं दास्यामि इति भीषयति। तर्हि ततः
कथा वयं जानीमः यत् भगवता शङ्करेण मार्कण्डेयस्य रक्षणं कृतं। यदि अधिकम् अध्ययनम् आवश्यकम् अस्ति चेत् अधिकम् अध्ययनं कर्तुम् इच्छा अस्ति चेत् भवद्भिः शिवरहस्यम् इति ग्रन्थस्य चतुर्थे अंशे चतुर्दशाध्यायस्य अध्ययनं भवेत् इति भविष्यति अस्माकं श्रावणमासस्य साफल्यम् इति। तत्र अन्तिमः श्लोकः फलश्रुतिः अस्ति यत् मृत्युभीतमृकुण्डुसूनुकृतस्तवं शिवसन्निधौ यत्र कुत्र च यः पठेन्न हि तस्य मृत्युभयं भवेत् पूर्णमायुररोगितामखिलार्थसम्पदमादरात् चन्द्रशेखर एव तस्य ददाति मुक्तिमपि स्थिरा। तर्हि तत्र कथितमस्ति यत् मृत्योः भयः तु आसीत्, यमस्य दर्शनेन मृत्योः भयः उत्पन्नः मार्कण्डेयाय। तर्हि मृत्योः भयस्य कारणेन स्तुतिः कृता केन? मार्कण्डेयेन। शिवसन्निधौ, शिवस्य सन्निधौ लिङ्गस्य पार्श्वे स्थित्वा, लिङ्गस्य निकषा स्थित्वा स्तुतिः कृता। यत्र कुत्र च यः पठेन् न हि तस्य मृत्युभयं भवेत्। यः कोऽपि जनः श्रीचन्द्रशेखराष्टकस्य पठनं करिष्यति तस्य मृत्योः भयं न भविष्यति। मृत्यु आगच्छति, अहं तु शिवभक्तः अस्मि, कैलासे अस्ति मम गमनं, मृत्युः आगच्छति चेत् आगच्छति। वक्तव्ये सारल्यता अनुभूयते, कर्तव्ये काठिन्यम्। पूर्णमायुररोगितामखिलार्थसम्पदमादरात्। पूर्णम् आयुष्यं लभते जनः अस्य पठनेन, अरोगिता लभते, रोगस्य आगमनं न भविष्यति। अखिलार्थसम्पदमादरात्, समेषाम् अर्थानां सम्पत्तीनां च आदरेण भवतां गृहे आगमनं भविष्यति, भवताम् आदरेण। चन्द्रशेखर एव तस्य ददाति मुक्तिमपि स्थिरा। चन्द्रशेखरः एव तस्य भक्तस्य ददाति, किं ददाति? स्थिरा मुक्तिं ददाति इति अत्र अस्माकम् अद्यतनीयः श्रावणमासस्य प्रथमदिवसस्य प्रकल्पः गुरुकृपया, भगवतः श्रीसोमनाथस्य कृपया, पित्रोः आशीर्वादेन च सम्पूर्णः अभवत् इति अस्माकं परमं सौभाग्यमस्ति। तर्हि अन्तिमश्लोकैः वयं सर्वे अस्य सत्रस्य अन्तं प्रति गच्छामः। तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर, यादृशोऽसि महादेव तादृशाय नमो नमः। इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः, अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः। धर्मस्य विजयो भूयादधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद्विश्वस्य मङ्गलम्। ॐ शान्तिः शान्तिः शान्तिः। श्रीगुरुभ्यो नमः।